सर्वेषु माधवः धेनोरवसावृतवृतवृतवृतः दक्षिणावर्तवर्णे दिव्यश्री पूर्णकुम्भाजरूपमणिका पुष्पमाला पताका सत्यमाचन्द्रतमवादिवलतम काञ्चनम शुक्लधनम मुक्तामाणिक्यराजासुखविकलपुरम कुर्वन्तु मङ्गलम्। श्रीमदपङ्कजवेष्टर हरिहर वायो महेन्द्र चंद्रभास्कर वीतपालवर्णा धर्माधिपालक प्रद्युम्नासुरगणसुभितम चिन्तामणि कौस्तुभम स्वामी शक्तिस्तुमङ्गलमधरम कुर्वन्तु ते मङ्गल कुर्वन्तु ते मङ्गल। सर्वेषां मङ्गलं भवतु, सर्वेषां भद्रं भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां सुखिनः भवतु। अयमारब्ध कर्मः।